त्रैलोक्यमोहनमहागणेशकवचम् अस्य श्रीमहागणपतिकवचमहामन्त्रस्य शिव ऋषिः गायत्री छन्दः गणपतिर्देवता क्लौं बीजम् स्वाहा शक्तिः गणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ श्रीं अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ क्लीं मध्यमाभ्यां नमः। ॐ ग्लौं अनामिकाभ्यां नमः। ॐ गं कनिष्ठिकाभ्यां नमः। गणपतये करतलकरपृष्ठाभ्यां नमः। ॐ श्रीं हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ क्लीं शिखायै वषट्। ॐ ग्लौं कवचाय हुम्। ॐ गं नेत्रत्रयाय वौषट्। गणपतये अस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् हस्तीन्द्राननमिन्दुचूडमरुणच्छायम् त्रिनेत्राम्रसात् आश्लिष्टम् प्रियया सपद्मकरया स्वाङ्गस्तया सन्ततम्। बीजापूरगदेक्षुकार्मुकरुचा चक्राब्जपाशोत्पल व्रीह्यग्रस्वविशानरत्नकलशान् हस्तैर्वहन्तम् भजे। ॐ ह्रूं बीजम् शिरः पातु केवलम् मुक्तिदायकम्। श्रीं बीजम् अक्षिणी पातु सर्वसिद्धिसुखप्रदम्। हृल्लेखाश्रोत्रयोः पातु सर्वशत्रुविनाशनम्। कामबीजकपोलौ च सर्वदुष्टनिवारणम्। ग्लौं गं च गणपतये वाचम् पातु विनायकः। वरबीजम् तथा जिह्वामरम् हस्तयोस्तदा। सर्वजनम् च मे बाहुद्वयम् पातु गणेश्वरः। पातुमेव च हृदयम् पातु सिद्धीश्वरो मम। नाभिम् मे वरदो पातु सर्वसिद्धिविनायकः। जङ्घयोर्गुल्मयोः स्वाहा सर्वाङ्गम् विघ्ननायकः। गणेशस्त्वग्रतः पातु गणपतिः पृष्ठतस्तथा। दक्षिणे सिद्धितः पातु वामे विश्वान्तहारकः। दुर्जयो रक्षतु प्राच्यामाग्नेयाम् गणपस्तथा। दक्षिणस्याम् गिरिराजो नैऋत्याम् शम्भुनन्दनः। प्रतीच्याम् स्थाणुजः पातु वायव्याम् सिंहवाहनः। कौबेर्यामीश्वरः पातु ईशान्यामीश्वरात्मजः। अधो गणपतिः पातु ऊर्ध्वम् पातु विनायकः। एताभ्यो दश दिग्भ्यस्तु पातु नित्यम् गणेश्वरः। इदम् कवचमाहात्म्यम् न देयम् यस्य कस्यचित्। यस्य स्मरणमात्रेण मृत्योर्मृत्युर्भवेत् स्वयम्।